श्रीहनुमानस्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं। हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानत। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानत। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानत। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानत। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्त कुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथामस्तु सन्देहो हरिः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्।